ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तः शान्तः शान्तिः। अथ तृतीयोऽध्यायः ध्यानम्। So we're going to start third chapter, new chapter. ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षोमां शिरोमालिकाम्. So first is Sonali ji, next is Indira ji, Geeta ji, Shanta ji, and Arvind ji, I think has joined last one. Yes, this order, please. अथ तृतीयोऽध्यायः ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षोमां शिरोमालिकाम्। अथ ॐ Two times here. twice. Yeah. Okay. ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षोमां शिरोमालिकाम्। अथ तृतीयोऽध्यायः ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम्। उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम्। अथ तृतीयोऽध्यायः ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम्। अथ तृतीयोऽध्यायः ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमाम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम्। ॐ अथ तृतीयोऽध्यायः ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम्। उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम्। रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिम्बरम्। रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिम्बरम्। रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम्। रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम्। रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम्। रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम्।
रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् रक्तालिप्तपयोधराञ्जपवटीं विद्यामभीतिं वरम् रक्तालिप्तपयोधराञ्जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षोमां शिरोमालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षोमां शिरोमालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधराञ्जपवटीं विद्यामभीतिं वरम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधराञ्जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविमलस्वक्त्रारविन्द विलसद् not विमलद विसलद विलसद् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम्
त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं Astabjair दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् Astabjair Trinetra Vaktrarvindashriyam. हस्ताब्रै Not Brair. Astabjair. अष्टाब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् ॐ हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् Devim Bhaddhahimam Shuratnamukutam Vande Ravindasthitam. Devim Baddhahimam Shuratnamukutam Vande Ravindasthitam. देवीं बद्धहिमां शूरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमां शूरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमां शुरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमां शुरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमां शूरत्नमुकुटां वन्दे रविन्दस्थितां देवीं बद्धहिमां शूरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमां शुरत्नमुकुटां वन्दे रविन्दस्थिताम् देवीं बद्धहिमां शुरत्नमुकुटां वन्दे रविन्दस्थिताम् Dhyanam Om Udyadbhanusahasrakanti Marunakshomam Shiromalikam Raktaliptapayodharam Japavatim Vidyamabhitim Varam हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् वक्त्रारविन्दश्रियम् देवीं बद्धगिमां शुरत्नमुकुटां वन्दे रविन्दस्थिताम्. I think one time is enough. ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीं बद्धहिमां शुरत्नमुकुटां वन्दे रविन्दस्थिताम् ध्यानम् ॐ
उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरान् जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम् ध्यानम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम् ध्यानम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम् ॐ ध्यानम् उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरान् जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः I think meter is okay, right? In tune. निहन्यमानं तत्सैन्यमवलोक्य महासुरः ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः निहन्यमानं तत्सैन्यमवलोक्य महासुरः ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चक्षुरः कोपात्. How do you split सेनानीश्चक्षुरः? सेनानीः चक्षुरः चक्षुरः. सेनानीः. Senanih, what is the Pratipadikam? Senani. सेनानी Senani is a Pratipadik. Ikaranta Shabda. What linga? Striling. Pullinga. Oh, Nadi Yes. Shabda. So in Pullinga also we have Dirga Ajanta Shabdas. They're all special Shabdas. You know. Special in the sense, yeah, we see some of the Shabdas. In Shabda Manjari you will see as Vishesha Shabdaha. Senani.
Senanyau, Senanyah. Akaranta Shabda also is a Pullinga. Senanischakshurakopadyayo yodhumathambikam. Senanischakshurakopadyayo yodhumathambikam. सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् सेनानीश्चक्षुरः Shura. Chikshahara, name of the person. The Senadipati. Senanihi means Senadipati, the commander in chief. The army is Chikshuraha. It's name of the person. सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् सेनानीश्चिक्षुरः कोपाद्ययो योद्धुमथाम्बिकाम्. We can do from Om Rishi Uvacha. Oh. Rishiruvacha. Both lines together, Sharanji. Oh, sorry. Okay. Sorry. I'm fine. Yeah. We are doing second line only, right? It's okay. Yeah. Sorry. Yeah. Please do it. So, सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् सेनानी चिक्षुरः कोपाद्ययो योधुमताम्बिकाम् सेनानी चिक्षुरः कोपाद्ययो योधुमताम्बिकाम् सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमताम्बिकाम् सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमताम्बिकाम् सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् Om Rishiruvacha Nihanyamanam Tatsainyamavalokya Mahasuraha Senanischakshurakopadyayo yodhumathambikam. Om Rishiruvacha Nihanyamanam Tatsainyamavalokya Mahasuraha Senanischakshurakopadyayo yodhumathambikam. ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपद्ययौ योद्धुमथाम्बिकाम् Kopad, not Kopad. Kopad. कोपाद्ययौ ओके ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानी चिक्षुरः कोपाद्ययो योधुमथाम्बिकाम् निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानी चिक्षुरः कोपाद्ययो योधुमथाम्बिकाम् Chikshuraha, Chikshurak, Kopad, Yodhu, Dakara, Dhakara. Is that? ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमताम्बिकाम्
ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चक्षुरः कोपाद्ययौ योद्धुमताम्बिकाम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम् This chapter is Nagishasura Vada. Nagishasura is not yet destroyed. And of course, Senani also is the Tiksharaha, both of them. Army is destroyed in the previous chapter. Previous chapter is Nagishasura Sainya Vadha Vadho Nama Dvitiyodhyayaha. This will be Nagishasura Vadho Nama Tritiyodhyayaha. So that Senani is also left out. So having seen the army, his army is destroyed by Devi, Kopad, out of anger, he approached Devi, Yodhum, to fight. Simple shloka. You can, with a little Sanskritam, we can understand. Sadevim Sharavarshena Vavarsha Samare Suraha. Sonali. Sadevim Sharavarshena Vavarsha Samare Suraha. सदेवीं शरवर्षेण ववर्ष समरे सुरः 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 यथा मेरुगृगे शृङ्गं तोयवर्षेण तोयदः यथा मेरुगिरे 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 शृङ्गन्तो यवर्षेण तो यदः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तो यदः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः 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 यथा मेरुगिरे शृङ्गन्तो यवर्षेण तोयदः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तोयदः सदेवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः सदेवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः सदेवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः
स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तदेवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तो यदः स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तो यदः स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तदेवीं शरवर्षेण ववर्ष समरे सुरः यथा मे रुगिरे शृङ्गं तोयवर्षेण तोयदः स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मे गृगिरे शृङ्गं तोयवर्षेण तोयदः स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तो यदः स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तो यदः तस्य छित्त्वा Pachandi. That agama, no? Tukagama Sandhi, which is optional in fact. Padanta Dva. It can be Tasya Chitva also correct only. So Chakara is optional if it is if it is the Raswa vowel at the end of the Padam followed by Chakara, then the Tukagama is optional. Have we come to that up to that level? Sonaliji, not yet, huh? No. You have to work. Sandhi is important. You just watch the classes. Pick up Sandhi. Tasya Chitva. Even if I done Tasya Chitva, that is correct only. Okay. Tasya Chit. Here it is option. Like Gayatri, there Dirgata also. First choice is. But within a Padam, there is no choice. Chakara Tukagama Sandhi, then become Chakara. That is a must. Tasya Chitva Tato Devi Leelayaiva Sharotkaran. Tasya Chitva Tato Devi Leelayaiva Sharotkaran. तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् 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 तस्य चित्वा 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 ततो देवी लीलयैव शरोत्करान् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् जघानतुरगान् बाणैर्यन्तारं चैव वाजिराम् जघानतुरगान् बाणैर्यन्तारं चैव वाजिराम् वाजिनाम्
नाम जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् जगानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् जगानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् Jaghana, what is the meaning Jaghana? See, we have seen Shatrugnaha, Vritragnaha, Gha, Gha. Gha comes in the place of Han. Han means to kill. So wherever you have Gha, you can take that in the meaning of destroying, killing. So that is, you'll see it, Gha. And of course, it has come in the place of Hakara. Jagana is killing. Jagana. Okay. And Adanta Nakara is there. Why? I mean, will the Drepanuswara Sandhi happen or not? Toragan Banaihi. No. For that, what should follow is cha or something. What is Chow should follow. It's not Chow. a Chow letter. It's not chow It's a soft consonant. It is a hush letter, not Chow. Chow is a subset of Kar. Doesn't happen. Tasya chitva tato devi leelayaiva sharotkaran jaghanaturagan banaiyantaram chaiva vajinam tasya chitva tato devi leelayaiva sharotkaran jaghanaturagan banaiyantaram chaiva vajinam. तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् तस्य चित्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् तस्य चित्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् Turagan, Sharotkaran, then
What are these? Raman. And all these are Ditya Bhagavachanam. Yantaram, Kartaram, Dataram, Yantaram, Vikaranta, Yantru. The one who drives. Vajinam is Vaji is horse. Vajin, Vaji, Vajino, Vajinaha, Vajapeyi. That yajna which involves the sacrifice of the horse. I mean, that's Ashwamedha and Vajapeyi, they say. Vajin, Vajinam. The Vajinam Yantaram, driver of the horses. Chicheda, here Chakara, the Tukkagama, it's a must. So we cannot say Chicheda only. Because within a Padam. Chicheda Chadhanu Sadyo Dvajam Chati Samuchritam. Chicheda Chadhanu Sadyo Dvajam Chati Samuchritam. चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितम् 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 विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः छिन्नधन्वानमाशुगैः So Ashugai is a nice word. Ashu means swiftly. Gai means ga means go. Gam dhatu, ga. That which goes swiftly. What? In the context here it is arrow. You can say missile also, gun also, bullet also. Ashugai, right? Anything which goes swiftly. Ashukavi. Yes, very good. Ashukavi. That moment spontaneous Kavi will come. Ashukavi. Right? Ashukavi, yeah. And Ashu has got a meaning of another. Ashutosha Ananda. Ashutosha Ananda when Swami was there. Ashutosha, I mean, in R.K. Mutt when Swami was there. Ashutosha is Lord Shiva, who becomes satisfied Ashuhu quickly. No, you don't have to do any big thing. Just pour water on its head, he becomes happy. Tosh is tush dhatu. Yes, same. Tush dhatu, satisfied, pleased. He's pleased. One who can be pleased. Very quickly. Yeah. Immediately. Easily. Easily, yes. Easily. That which travels easily, that which travels here, it's quickly, that in that meaning. Yeah. Ashugai. Ashu gacchati. Huh? Horses are also called Ashwa. Is that the same? No, that is different. Okay. Yeah, please stand. विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः
विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः. What is Dhanvanam? We must know. I mean, those who are attending the Sanskrit class, please must know what is this. Dhanvanam. Be able to trace the Pratipadikam through the form by relating to the known Shabda. Dhanvanam, then what Vibhakti, what Vachanam, that relative Shabda, and from that Pratipadikam. Similarly, for this Shabda also Pratipadikam. So that's, trying to connect, by relation, association. So Dhanvanam means similar to what? Is it not similar to Atmanam? See, this is where the Shabda, why I'm asking you to memorize, create samskara. Immediately you can connect. Dhanvanam, it's like it cannot be Guru, it cannot be Hari, it cannot be Harina. Come on, Dhanvanam. Don't take it as Shashti Vibhakti, not possible. Will be the Shashti. Ramanam, Harinam, Gurunam. Here Dhanvanam, Atmanam. If Atmanam is second case, Ekavachanam of Atman Shabda, then Dhanvanam must be second case, Dvitiya Vibhakti Ekavachanam of what Shabda? Dhanvan. Dhanvan. Dhanvan Shabda. The one who has got Dhanu. Dhanvan. So referring to the person, Chinna Dhanvana, whose Dhanus are cut. So the 1 would be? Dhanva, like Atma, Dhanvano, Then where does the word Dhanvi come from, Sharanji? Where is Dhanvi here? I know, not here, but I mean, I've heard that name, Dhanvi. Possible. Like Tapasvin, there will be another pratyaya, any pratyaya can come. Okay. Chicheda chadanu sadyo dhvajam chati samuchritam vivyadha chaiva gatreshu chinna dhanvanamashugaihi Chicheda chadanu sadyo dhvajam chati samuchritam Vivyadha chaiva gatreshu chinna dhanvanamashugaihi चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुगैः. Gotra means problem, huh? Gatra is the limbs. Gotra means your Vamsha itself you're destroying, huh? Of course, here it's what's happening. Gatra is limbs. Sidanti mama gatrani. Gita. Okay. Yeah. चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुगैः चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुगैः चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुगैः चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः चिच्छेद च धनुः सद्यो ध्वजं. Okay, anyway, it's fine. Okay, continue. Another person was there. Shantaji was there. Sorry, continue. चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितं विव्याध चैव
गात्रेषु छिन्नधन्वानमाशुघैः चिच्छेद छदनुः सद्यो ध्वजं छाति चमुत्सृतं विव्याध Samuchritam. चैव गात्रेषु समुत्सृतं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः चिच्छेद च धनुः सद्योध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः चिच्छेद च धनुः सद्योध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः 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 सच्छिन्नधन्वा विरथो हताशो हतसारथिः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः. Here also it is Tugagama. Sachinna. No. Yeah, that is, yes. That is, yes. Sachinna. There it is. Not Tukagama, Kamitam, but Tukagama. That is Satta it is. Okay. It is. Jashtvam, Shchutvam, Chartvam. Yeah. So it is not Saha and Chinna. We cannot do Tukagama. Saha is Visarga is gone. Huh? Okay. So if it Visarga is, even if it is there, that Visarga will go away. After that, Tukagama will not come. Okay. It is Satta. Satta becomes just a Shtutas only. That's it. Abhyadhavatatam devim khadgacharmadharo surah. Abhyadhavatatam devim khadgacharmadharo surah. अभ्यधावत तां देवीं खड्गचर्मघरोऽसुरः Chatma khadgacharmadharo, not garo. I said dharo only, Sharanji, but some alert came on my thing, so it got distorted probably. Okay. अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः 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 सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः
अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः Sonali. सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्म धरोऽसुरः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः तच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सच्छिन्नधन्वा विरथो हताशो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः तच्छिन्नधन्वा विरतो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्म धरोऽसुरः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गश्चर्मधरोऽसुरः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि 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 आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्येति वेगवान् आजघानभुजे सव्ये देवीमप्यति वेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान्
आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान् आजघानभुजे सव्ये देवीमप्यतिवेगवान् सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे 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 सव्ये देवीमप्यतिवेगवान् सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे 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 सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन तस्याः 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 खड्गो भुजं प्राप्य पफाल नृपनन्दन नृपनन्दन तस्याः खड्गो भुजं प्राप्य पफाल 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 नृपनन्दन ततो जग्राहशूलं सकोपादरुणलोचनः ततो जग्राहशूलं सकोपादरुणलोचनः ततो जग्राहशूलं सकोपादरुणलोचनः ततो जग्राहशूलं सकोपादरुणलोचनः।
ततो जग्राहशूलं स कोपादरुणलोचनः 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 तस्याः खड्गो भुजं प्राप्य प्रफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य प्रफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दनः ततो जग्राह शूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दनः ततो जग्राह नृपनन्दन not नन्दन Nandana. Sambodhana, not Nandanaha. Okay. ततो जग्राह शूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दना ततो जग्राहशूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दना ततो जग्राहशूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दनः नन्दन ततो जग्राहशूलं स कोपादरुणलोचनः Not तस्याः Gopa. It is Gopa, not Gopa. कोपा या तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दनः ततो जग्राहशूलं स कोपादरुणलोचनः Oh, Nirpanandana, not Nandanaha. कोपादरुणलोचनः One mistake. And Gopa, not Gopa. को- Gopad. कोपादरुणलोचनः कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः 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 चिक्षेप च ततस्तत्तु
तत्तत्तु भद्रकाल्यां महासुरः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः ततो नेक्स्ट वन what is जाज्वल्यमानं जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात्. It's तेजोभिः only. It has become तेजोभिः. Is it typing mistake? It is तेजोभिः, not तेजोभिः. तेजोभिः, is there any word in the language? No? Ikaranta shabda, tejobi shabda, right? no Not there. Should be a mistake there. Is it a mistake? It is not a mistake. Tejobihi, repa followed by repa. Then preceding is become dirgha. Mistake means you all have to say yes, yes, mistake. What mistake? We are the mistakes, huh? We commit mistakes. Okay, chant. Sandhi. refa followed by refa The repa will vanish, preceding and letter will become dirgha. दीर्घ यथाग्ने दागिका shakti Ramakrishna sitahiya. That's what I chant in Ramakrishna, but that Shakti becomes same thing here also. Okay. This chant. जाज्वल्यमानं रविबिम्बमि वाम्बरात् रविबिम्बमिवाम्बरात् जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात्. Swanaji, for you only. If Sandhi's knowledge is not there, we will take Tejobi like Nadi Shabda, Tejobi, Tejobhyau. Doesn't exist in the language at all. So, without Sandhi, how do we know? How do you split? Not possible. Sandhi is important. Sandhi ilena, Sanskritam Sandhi Tirchunu. You know. Yeah, please chant. जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् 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 चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः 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 जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात्
चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् चिक्षेप चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् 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 दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत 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 दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत दृष्ट्वा तदा तच्छूलं देवी शूलममुञ्चत दृष्ट्वा तदा तच्छूलं देवी शूलममुञ्चत दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधा तेन नीतं स च महासुरः तच्छूलं शतधा तेन नीतं स च महासुरः तच्छूलं शतधातेन नीतं स च महासुरः तच्छूलं शतधातेन नीतं सा च महासुरः तच्छूलं शतधातेन नीतं स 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 च महासुरः I think this Ramanand Sagar and other and all would have read this all this shloka. In Ramayana Mahabharata, you will see the warriors throwing weapons. Both will come in the TV. You would have seen, no? Both will come, then one will get split. So similarly, Devi throws a javelin, the other the javelin from the Asura, it becomes 100 pieces. One will be Agni Astra, other will be Varuna Astra. In Ramayana, would have seen Ramanand Sagar. Probably that visualization taken from the shloka, possibly. Tada Devi apatachulam. That Asura threw the shula. Then Devi also threw her shula. Then the shula of the Asura
broke into 100 pieces. Right? The word Shatada is means apatat, is it? Apatat and shulam. yeah, apatat, not apatat. Apatat. Yeah. Apatat. Throw. So drishtva tat apatat. Drishtva tada. Tada. Tada Tada. and Then. apatat. They have not given the avagraha. So Tatu. it's Okay. Drishtva tatu apatachulam. Yeah. Tatu only, not tada. tat. Tada also will work, but tatu is better. Yeah. Tatu shulam apatat. Tatu shulam drishtva. That shula which is, thrown, apatat, thrown towards the Devi, towards to the Devi. Devi, that shulam, drishta having seen, then Amunchata, Devi released her shula. Then that shula split the shula of the Asura into 100 pieces. Shatadha. Shatadha. Drishtva tada patat. So tada patat shulam is tat plus apatat plus shulam. Shulam is shulam. Shulam. What sandhi? Sandhi is there. Shulam has become chulam. Shatva sandhi, which is optional. Yes. Not Chatva. I'm talking about cha. That is Chutva. chakara. Chutva. No. Chutva. That is takara becoming chakara. This is Oh, okay. Chakara. shashchoti. Chatvam, which is optional. Chatvam. Last in the series, I think. Yes, last in the series, which is optional. Drishtva tada patachulam devi shulamamunchata tachulam shatadhatena nitam sacha mahasuraha. Drishtva tada patachulam devi shulamamunchata tachulam shatadhatena nitam sacha mahasuraha. दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं च स च महासुरः दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन तेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः Stop here. Finish lokas. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha
हरिः ओम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवि प्रसीद परमेश्वरि विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरि ॐ तत्सत् सर्वं ब्रह्मार्पणमस्तु धन्यवादः धन्यवाद जी। धन्यवाद शरण जी। धन्यवाद शरण जी।